श्री ब्रह्माण्ड पुराणतः सहस्त्रं रं रम् अतिपाटलवलवराब्जं धृतहे मातृविग्रहम् आञ्जनेयं सङ्खचर पाणिं चेतसि धीमहि व्यत्यस्तचरणाम्बुजं दरार्यभयभयद्राक्ष मालापट्टिकयायुतं पारिजाततरुर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरेर्ध्यानसंस्थितम् सर्वावीष्टप्रदमनं ्रीणा हनुमन्वन्तमुपास्महे नारदुवाच स्थानानामुत्तमं स्थानं किं स्थानं वदमेऽपितः ब्रह्मोवाच ब्रह्मन्मधुराविवादोन् नारायणकपीशयोः हं संप्रवृमि सावधानमनाः शृणु एकमासाद्वरदः वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवम् का चल का चल वल्लभ काचल वल्ल हनुमानजनाशोनो राम जितेन्द्रिय का देव काम्याना येन, प्रदास्यामि हरेः पदम्नम् घटिकाचलसंस्थाने घटिकाम्बसति यदि समुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्र सलोच्य न भरे तस्मातस्थान पवित्रमतिदुर्लभम पूर्वा पश्चिम भागे दक्षिणाधेस्तोत्तरे दक्षिणे भागे पर्वते चले घटिचे सर्वे तपस्तप्यन्ति सादरम् पंचाक्षर महामंत्रम् द्विषट्कम् च द्विजातीनाम् नाम मंत्रम् उदाहृतम् तत्र ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुमुत्र भजे निम सर्वावर्जि सेवते मंडलम तथा वै हर्दमंडलम वातते नि वायुमुत्र प्रसाद तस्मा भोपुत्रवास घटिका चले नारदुवाच कथम वा सह प्रकर्तव्यो घटिका चलमस्तके केन मंत्रेण बलवान आंजनेय प्रसीदति विधानं तस्य मंत्रस्य होमं चैव विशेषतः कियत् कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मोवाच ब्रह्मतीर्थे तत्स्नत्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमश्मसहस्रकं जपे नियमतः शुद्ध परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणुनारदतत्त्वतः तमञ्जनानन्दनबिन्दुबिम्ब निभाननं सुन्दरमरप्रमेयम् सीता सुतम सूक्ष्म गुण श्रीराम पादार्पण चित्तवृत्यम एवम ध्यात्वा सदा भक्त्या ततपाद जलजवं खुदा चथुरथान शीन होमम्बा करतव्यं पायसेन विधिना विधियुक्तस्तु विदत्वा घटका शलम जगाम जयमन्विक्षिन् इन्द्रियाणा एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि दे। वायुपुत्रप्रसादतः स्वस्ति श्रीब्रह्माण्डपुराणतः श्रीघटकाचलहनुमतस्तोत्रं सम्भो